श्रीगुरुभ्यो नमः। तदनन्यत्वम् आरम्भणशब्दादिभ्यः अभ्युपगम्य च इमं व्यावहारिकं भोक्तृभोग्यलक्षणं विभागं स्याल्लोकवत् इति परिहारोभिहितः न त्वयं विभागः परमार्थतोऽस्ति यस्मात् तयोः कार्यकारणयोः अनन्यत्वम् अवगम्यते इत्यादिना इदानीं जगन्मिथ्यात्वं निरूप्य वास्तविकं समाधानम् उच्यते। भोक्तृभोग्यलक्षणः यः विभागः सोऽपि परमार्थतो नास्ति इत्युक्त्वा समाधानं दीयते। एवञ्च पूर्वस्मिन् अधिकरणे प्रश्नस्य यत् समाधानम् उक्तं तन्न पर्याप्तम् इति भाति, तन्न वास्तविकं समाधानं। किन्तु वास्तविकं समाधानं तु जगन्मिथ्यात्वमादाय वक्ष्यमाणं यत् समाधानं तदेव वास्तविकं समाधानम् इति भवति। तत्र कुतः इति अस्माकं शङ्का भवति। यतोहि पूर्वाधिकरणे उक्तमपि समाधानं सम्यगेव जातं। यतः पूर्वपक्षिणा उक्ता या व्याप्तिः सा तस्याः व्यभिचारं प्रदर्श्य सा निराकृता, तर्हि समाधानं सम्यगेव आगतं। जगन्मिथ्यात्वं तु अस्तु, तत् न वक्तव्यमिति न, परन्तु तथैव समाधानं वक्तव्यमिति कुतः? एवञ्च जगन्मिथ्यात्वं व्युत्पादनीयम् इति कृत्वा किञ्चित् अधिकरणं प्रवर्तते इत्यत्र आक्षेपो नास्ति, समीचीन एव विषयः। परन्तु पूर्वाधिकरणे पृष्टस्य समाधानाय इत्थं निरूपणीयमिति किमर्थं? तस्य पूर्वाधिकरणोक्तस्य समाधानस्य अपर्याप्तता कुतः इति वक्तव्यं। तच्च अस्मिन्नेव अधिकरणे अग्रे स्पष्टीभविष्यति, तदानीमेव वक्ष्यामि। इदानीम् अग्रे पठामि। तयोः कार्यकारणयोः अनन्यत्वम् अवगम्यते। अनन्यत्वं नाम व्यतिरेकेण अभावः। अत्रैव उच्यते कार्यम् आकाशादिकं बहुप्रपञ्चं जगत् कारणं परं ब्रह्म तस्मात् कारणात् परमार्थतः अनन्यत्वं। परमार्थतः अनन्यत्वम् इति किञ्चित् परमार्थतः इति योजितम्। अनन्यत्वम् इत्येव सूत्रे अस्ति। तस्माद् अनन्यत्वं तदनन्यत्वम्, अन्यत्वं भेदः, अनन्यत्वं भेदाभावः, तस्मात् अनन्यत्वं तस्मात् भेदाभावः, व्यतिरेकेण अभावः इत्युक्तं। भिन्नभेदेन अभावः कार्यस्य अवगम्यते। कुतः? आरम्भणशब्दादिभ्यः इति। आरम्भणशब्दः इत्युक्ते यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् वाचारम्भणम् इति श्रुतिः। अत्र श्रुतिमेव साक्षात् अत्र हेतुतया उपन्यस्यति सूत्रकारः इति। व्यतिरेकेण अभावः इत्यस्य कः? वदामि। अत्र व्यतिरेकेण अभावः यथा श्रुतिः अर्थः भिन्नत्वेन अभावः इति। कारणात् भिन्नत्वेन कार्यस्य अभावः एवम्। अत्र किञ्चित् वक्तव्यमस्ति, तदुक्त्वा अग्रे गच्छामि। स्वातन्त्र्यसत्ता नास्ति इति पर्यवसानं वक्तव्यं, परन्तु तद्भवति वा इति चिन्तनीयं। प्रथमतः तदनन्यत्वम् इति अंशः मिथ्यात्वनिरूपणतात्पर्यकः सूत्रे इति कथं ज्ञायते इति प्रष्टव्यं। तदनन्यत्वं तच्छब्देन कारणं गृह्यते। कारणात् कार्यस्य अनन्यत्वं नाम भेदाभावः, तावदेव। अनन्यत्वं नाम भेदाभावः इत्येव सिद्ध्यति। एवञ्च कार्यकारणयोर्भेदो नास्ति इति तु साङ्ख्यादीनामपि सम्मतमेव। अत एव रामानुजीयाः अपि किं कुर्वन्ति, तत्र विशिष्टाद्वैतिनः कार्यकारणयोः भिन्नद्रव्यत्वं नास्ति इत्येवं परतया सूत्रं योजयन्ति, श्रुतिमपि तथैव योजयन्ति। भिन्नद्रव्यत्वं नास्ति, इदं भिन्नं द्रव्यं न। अनेन वैशेषिकमतस्य निराकरणं भवति। वैशेषिकमते उपादानकारणम् उपादेयं च भिन्नं भिन्नं, तन्तुपटयोर्भेदः वास्तविकभेदो वर्तते। समवायी समवेतयोः तथा नास्ति। अत्र कपालघटयोः यथा ते वास्तवं भेदं वदन्ति, कपालम् इति अन्यद्रव्यं, घट इत्यन्यद्रव्यं, तथा अत्र नास्ति।
अस्माकं मते अनयोर्द्रव्यभेदो नास्ति इत्येवं परं सूत्रम् इति योजयन्ति। इदानीं तर्हि परिणामवादे पर्यवसितम्। परिणामवाद एवम् एवम् अवयवसंस्थानविशेषः तावदेव आयातं। साङ्ख्यैरपि इदं वक्तुं शक्यते खलु तदनन्यत्वं कार्यस्य। तर्हि तदपेक्षया कोऽपि विशेषः कः, कोऽपि विशेषो नास्ति इत्येव सूत्रात् यथाश्रुतं प्रतीयते। एवञ्च तदनन्यत्वं रामानुजीयैः अपि परिणामवादः अङ्गीक्रियते वा? अङ्गीक्रियते अङ्गीक्रियते इत्येव चिन्तयामि। एवं तथा अङ्गीकर्तव्यमेव, अन्यथा इदं साङ्ख्यमत नैयायिकमतापेक्षया कोऽपि विशेषो न स्यात्। एवञ्च भिन्नद्रव्यत्वं नास्ति इत्येव। कारणद्रव्यं कार्यद्रव्यं च भिन्नं भिन्नं द्रव्यं न, अनन्यत्वम् अन्यत्वाभावः तावदेव सूत्रकारेण उक्तम्। अधिकं च न कल्पनीयम् इति वदन्ति। विचार्यमाणे अस्माकमपि प्रायेण आपाततः तथैव प्रतीयते, विचार्यमाणे तु तथा न प्रतीयते इति वक्तव्यं। किम् इत्युक्ते सूत्रकारः श्रुतिमेव तत्र हेतुत्वेन उदाहरति आरम्भणशब्दादिभ्यः इति। तर्हि आरम्भणश्रुतौ वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इत्यादि वाक्येन विकारस्य अनृतत्वम् उच्यते इति तु स्पष्टम्, अथवा तत् स्पष्टीकर्तव्यम् अग्रे। तथा च श्रुत्यर्थः यदि मिथ्यात्वतात्पर्यकः स्पष्टीक्रियते, श्रुतिः मिथ्यात्वतात्पर्यिका इति, श्रुत्यर्थः मिथ्यात्वतात्पर्यिका इति न, श्रुतिः मिथ्यात्वपरा इति यदा स्पष्टीक्रियते तदानीं आरम्भणशब्दादिभ्यः इति तत्र हि अत्र सूत्रे हेतुकरणेनैव अत्रापि तदनन्यत्वं मिथ्यात्वमेव सूत्रकारेण विवक्षितम् इति ज्ञातुं शक्यते। अयम् एकः विषयः। इदानीं चिन्तनीयं तदनन्यत्वम् इत्यनेन कथं मिथ्यात्वं लभ्यते, अन्यत्वेन निषेधः क्रियते चेत् मिथ्यात्वम् आयाति वा इति। अत्र स्वरूपेण निषेधः पारमार्थिकत्वाकारेण निषेधः इति द्वेधा अद्वैतसिद्धौ सिद्ध्यादिषु विचारितमस्ति। मिथ्यात्वस्थले निषेधः यदा क्रियते स्वरूपेण निषेधः अथवा पारमार्थिकत्वाकारेण निषेधः द्वेधा अस्ति। तत्र स्वरूपेण निषेध एव कर्तव्यः इति नास्ति, पारमार्थिकत्वाकारेण निषेधः क्रियते चेदपि मिथ्यात्वं सिद्ध्यति इति वयं समर्थयितुं शक्नुमः। परन्तु अन्यत्वेन निषेधः कृतः इत्येतावता मिथ्यात्वं सिद्ध्यति वा इति शङ्का भवति। पश्यन्तु, पारमार्थिकत्वेन यदा निषेधः क्रियते प्रपञ्चस्य, तदा प्रपञ्चस्य व्यावहारिकत्वं सिद्ध्यति। व्यावहारिकत्वं वा प्रातिभासिकत्वं वा सिद्ध्यति। पारमार्थिकत्वं तत्र नास्ति इति। पारमार्थिकत्वाकारेण प्रपञ्चो नास्ति इत्युक्ते पर्यवसानं कुत्र, प्रपञ्चे पारमार्थिकत्वं नास्ति इत्येव। तर्हि व्यावहारिकत्वम् अनुमन्यते सम्यक्, प्रातिभासिकत्वं वा अस्तु तदपि अनुमन्यते इत्येवं पारमार्थिकत्वाभावलक्षणं मिथ्यात्वं सिद्ध्यति। पारमार्थिकत्वाभावो नाम मिथ्यात्वमेव इति वयं व्याख्यातुं शक्नुमः। तद्वदेव अत्रापि अन्यत्वेन निषेधः यदि क्रियते तर्हि अन्यत्वेन नास्ति इत्येव लभ्यते, अनन्यत्वेन तु अस्ति एव, एवं स्यात् खलु। अनन्यत्वेन अस्ति तद् अङ्गीक्रियते वा? ब्रह्मानन्यत्वेन प्रपञ्चस्तु अस्ति एव, ब्रह्मान्यत्वेन तु नास्ति। एवञ्च अन्यत्वेन नास्ति इत्युक्ते अन्यत्वं नास्ति इत्येव पर्यवसानं स्यात्। एवञ्च किं भवति, अन्यत्वं नास्ति इत्यत्रैव पर्यवसानं स्यात्। एवञ्च अन्यत्वमात्रं मिथ्या इति स्यात्, प्रपञ्चो मिथ्या इति न स्यात्। एवं किल, एवं दोषाः चिन्तनीयाः। अत्र सूत्रस्य योजने कर्तव्ये प्रश्नाः भवन्ति। अन्यत्वं नास्ति इत्यत्र पर्यवसानं स्यात्, प्रपञ्चो मिथ्या इति न, प्रपञ्चस्य अन्यत्वं मिथ्या इति स्यात्। एवञ्च ब्रह्म प्रपञ्चः इति पदार्थद्वयं नास्ति वस्तुतः इत्येव स्यात् इति शङ्का। तत्र उच्यते अत्र स्वरूपेण निषेधे कर्तव्ये तदनन्यत्वम् इति सूत्रयोजनं सूत्र शैली कुतः आगता इत्येव अन्ततो गत्वा वक्तव्यं। प्रथमतः इदं प्रतिज्ञायते अत्र स्वरूपेण निषेध एव विवक्षितः प्रपञ्चस्य इति। स्वरूपेण निषेधो विवक्षितश्चेत्
तदभावः इति सूत्रयितव्यमासीत् सूत्रकारेण एवं खलु नेह नानास्ति किञ्चन इतिवत् इह नास्ति ब्रह्मणि नास्ति तर्हि तदनन्यत्वम् इति वक्तव्ये तस्मिन्नभावः अभावः आरम्भणशब्दादिभ्यः इति सूत्रयितव्यमासीत् तस्मिन् ब्रह्मणि प्रपञ्चो नास्ति अभावः आरम्भणशब्दादिभ्यः इति किमर्थं न सूत्रितम् इत्यादि चोद्यम् आयाति। तदानीं वक्तव्यम् अत्र स्वरूपेण निषेधः एव विवक्षितः परन्तु स्वरूपेण निषेधस्तु साक्षात् नोच्यते परन्तु स्वरूपेण निषेधः पर्यवस्यति इति वक्तव्यम्। कथमित्युक्ते सूत्रकारेण किमर्थं तदनन्यत्वम् इत्येवं सूत्रम् आरचितम् इति चेत् अत्र अन्यत्वेन निषेध एव प्रथमतः सूत्रकारेण उच्यते परन्तु स्वरूपेण निषेधे पर्यवसानं भवति। यतोहि सामान्यतः नास्ति प्रपञ्चो नास्ति प्रपञ्चस्यैव स्वरूपेण निषेधः साक्षात् यदि क्रियते तर्हि कश्चित् क्लेशो वर्तते इति सूत्रकारस्य विवक्षा चिन्तनं। प्रपञ्च इति शब्देन जीवोऽपि गृह्यते तस्य स्वरूपेण मिथ्यात्वं नास्ति जीवस्य स्वरूपेण मिथ्यात्वं नास्ति एवञ्च जीवोऽपि निषिद्धः स्यात् तन्न भवेत्। एवं घटपटादिषु यः सदंशः चिदंशः अनुवर्तमानः वर्तते अस्ति भाति प्रियम् इत्येवम् उच्यते खलु। सदंशः चिदंशः इत्यादयः ये ब्रह्मस्वरूपान्तर्गताः अंशाः घटादिषु जडपदार्थेषु अनुवर्तमानो दृश्यते तस्य मिथ्यात्वं न वक्तव्यम्। एवञ्च केषामत्र निषेधः कर्तव्यः प्रपञ्चः इति प्रपञ्चो नास्ति इति एवं सामान्यतः निषेधो मास्तु तत्र प्रपञ्चशब्देन किं ग्राह्यम् इति स्पष्टीकर्तव्यं खलु। कस्य स्वरूपेण निषेधः कर्तव्यः इति चेत् ब्रह्मस्वरूप अनन्तर्गतः यः अंशः अत्र दृश्यकोटौ दृश्यत्वेन प्रतीयते दृश्याः ये पदार्थाः प्रतीयन्ते दृश्यत्वमेव अत्रापि हेतुः तत्र दृश्यत्वरूपहेतुमति पक्षे दृश्याः ये पदार्थाः प्रतीयन्ते ये दृश्यन्ते पदार्थाः तत्र ब्रह्मस्वरूप अनन्तर्गताः ये अंशाः भवन्ति तेषामेव स्वरूपेण निषेधः। ये तु ब्रह्मस्वरूप अन्तर्गताः अंशाः प्रतीयन्ते तेषां स्वरूपेण निषेधस्तु न कर्तव्यः किन्तु भेदांशमात्रं तत्र निषिध्यते इति वक्तव्यम्। एवञ्च जीवस्य निषेधः अत्र क्रियते वा इति पृष्टे जीवस्य निषेधस्तु स्वरूपेण निषेधस्तु न क्रियते भेदांशमात्रं निषिध्यते। एवं प्रपञ्चस्य घटपटादिप्रपञ्चस्य निषेधः क्रियते वा इति पृष्टे तत्रापि अनुगताः ये सदंशः चिदंशः आनन्दांशः वा सोऽपि अत्र प्रतीयते एव घटः इष्टः इत्यादौ आनन्दांशः प्रतीयते इति उच्यते खलु। एवञ्च ब्रह्मस्वरूपान्तर्गताः ये अंशाः तत्र प्रतीयन्ते तेषां निषेधस्तु स्वरूपेण न कर्तव्यः किन्तु तत्र भेदमात्रं निषेद्धव्यम्। एवञ्च ब्रह्मस्वरूपान्तर्गताः ये अंशाः प्रपञ्चगततया प्रतीयन्ते जीवे चैतन्यांशः घटादौ सदाद्यंशः एतेषां स्वरूपेण निषेधस्य अकर्तव्यत्वात् तत्र भेदमात्रस्य निषेद्धव्यत्वात् भिन्नत्वेन निषेधः अत्र क्रियते। भिन्नत्वेन निषेधे कृते किं भवति तत्र अपेक्षितांशे पर्यवसानं भवति। ब्रह्मस्वरूप अन्तर्गतांशापेक्षया भिन्नत्वेन यत् प्रतीयते तत् स्वरूपेण नास्ति इति अर्थे पर्यवसानं भविष्यति। सम्यक् अवधार्यताम्। ब्रह्मस्वरूप अन्तर्गताः ये अंशाः दृश्यकोटौ नाम दृश्यत्वेन दृश्याः प्रतीयन्ते तेषु अंशेषु किं ब्रह्मस्वरूपान्तर्गतान् अंशान् विहाय यः अंशः वर्तते तस्य अंशस्य स्वरूपेण मिथ्यात्वं ब्रह्मस्वरूपान्तर्गताः ये अंशाः तेषु अंशेषु भेदमात्रस्य मिथ्यात्वं
इत्येवं योजनीयमस्ति। तदर्थं तदनन्यत्वम् इति सूत्रम् उभयसङ्ग्रहाय तथा सूत्रं रचितम् इति। इदानीम् अस्माकं शास्त्रे कथं व्यवहारः इत्युक्ते जीवस्य स्वरूपेण निषेधो नास्ति, प्रपञ्चस्य स्वरूपेण निषेधो वर्तते इति वयं वदामः। तत् कुतः? इदानीं प्रपञ्चस्यापि सदंशः न निषिध्यते खलु। जीवस्य चैतन्यांशस्तु न यथा न निषिध्यते जीवे, किन्तु अन्यांश एव अन्तःकरणसंवलनाद्यंशः निषिध्यते। अन्तःकरणसंवलनम् अथवा अविद्यासम्बन्धः एतत् सर्वं निषिध्यते, स्वरूपं तु न निषिध्यते इति कृत्वा जीवस्य स्वरूपेण मिथ्यात्वं नास्ति इति व्यवहारः। प्रपञ्चस्य तु स्वरूपेण निषेधो वर्तते इति च व्यवहारः। परन्तु इदानीं प्रपञ्चस्यापि स्वरूपेण निषेधो न कर्तव्यः, यतः तत्र अस्ति भाति इत्याद्यंशस्य निषेधो नास्ति किल। एवञ्च किं जातम्, अन्ततो गत्वा जीवस्यापि कश्चिदंशो न निषिध्यते, कश्चिदंशो निषिध्यते। प्रपञ्चस्यापि घटपटादिप्रपञ्चस्यापि कश्चिदंशो निषिध्यते, कश्चिदंशो न निषिध्यते। एवञ्च तुल्यम् इति स्थिते जीवस्यैव प्रपञ्चस्यैव स्वरूपेण निषेधः, नाम भोग्यस्य भोक्तुश्च एवं विभागः क्रियतां। भोग्यभोक्तृविभागः इति खलु आयातं। तत्र भोक्तुः स्वरूपेण निषेधो नास्ति, भोग्यस्य तु स्वरूपेण निषेधः इति व्यवहारः कुतः आगतः इति च वक्तव्यं। तत्र उच्यते, पश्यन्तु, जीवस्य स्वरूपं नाम किं? तत् चैतन्यमेव स्वरूपम्, अन्यत्तु तत्र विशेषणम्। अन्तःकरणोपहितं चैतन्यं जीवः, एवं खलु जीवस्य लक्षणं वदामः। अन्तःकरणोपहितं चैतन्यम् अथवा अविद्योपहितं चैतन्यं। सर्वथापि चैतन्यविशेष्यकः बोधः जायते। चैतन्यं तत्र विशेष्यं भवति। तस्मात् तत्र विशेष्यतया यत् प्रविष्टं तदेव स्वरूपम्, अन्यत्तु विशेषणम्। अतः जीवस्य स्वरूपेण निषेधो नास्ति इति कथनस्य आशयः कः इत्युक्ते चैतन्यमेव तस्य स्वरूपं, तस्य अंशस्य निषेधो नास्ति। निषेधः कस्य? चैतन्ये विशेषणत्वेन प्रविष्टस्य अन्तःकरणसम्बन्धस्य अथवा अन्तःकरणादेः पदार्थस्य अल्पज्ञत्व इत्यादि अंशस्य निषेधः क्रियते। इति कृत्वा जीवस्य स्वरूपेण निषेधो नास्ति इति शास्त्रे व्यवहारः। प्रपञ्चस्य स्वरूपेण निषेधो अस्ति इति कुतः व्यवहारः? भोग्यप्रपञ्चस्य इत्युक्ते तत्र निषिध्यमानस्तु अंशः विशेषणांशः, विशेष्यांशो न तथा न। निषिध्यमानस्तु अंशः विशेष्यांशः, न तु विशेषणांशः। विपरीतमागतं। यतोहि सन् घटः इति प्रतीतिः, तत्र सदंशः विशेषणतया भासते, सः न निषिध्यते। कः तर्हि निषिध्यते? घटांशो निषिध्यते, सः विशेष्यतया भासते। तथा च घटस्य स्वरूपं नाम किं भवति? सदंशो न, किन्तु नामरूपाद्यंश एव तस्य स्वरूपं। जीवस्य तु स्वरूपं नाम नामरूपाद्यंशो न, चैतन्यं जीवस्य स्वरूपं, तस्य निषेधो नास्ति। घटस्य तु कस्मिन् अंशे निषेधः? नामरूपाद्यंशे निषेधः। स च नामरूपाद्यंशः तस्य स्वरूपं। तत्र विशेषणतया भासमानं सत्त्वं तु तस्य स्वरूपं न, किन्तु तत्कारणीभूतस्य ब्रह्मणस्वरूपं, तन्न निषिध्यते। एवञ्च घटादीनां निषेधे मिथ्यात्वश्रुत्या यदा निषेधः क्रियते तदा नामरूपाद्यंशस्यैव निषेधः क्रियते। नामरूपाद्यंशस्तु घटस्य स्वरूपमेव इति कृत्वा घटाद्यंशे स्वरूपेणैव निषेधः इति व्यवहारः। जीवस्य तु स्वरूपेण निषेधो नास्ति, तस्मात् जीवस्य स्वरूपेण मिथ्यात्वं नास्ति, भेदांशस्यैव मिथ्यात्वं। घटादेस्तु स्वरूपेणैव मिथ्यात्वम् इत्येवं शास्त्रीयः व्यवहारः सिद्ध्यति। एतच्च व्यवहारद्वयम् अपि सङ्ग्राह्यम् इति कृत्वा सूत्रकारेण तदनन्यत्वम् इति सूत्रं कृतम् इति। अयं सूक्ष्मांशः अवधारणीयः। इतः परं अत्र स्वरूपेण निषेधः कथं सूत्रे सङ्गृहीतः? नाम केन पदेन? तदेव न साक्षात् पदेन न सङ्गृहीतः, परन्तु स्वरूपेण निषेधः इति यः शास्त्रे व्यवह्रियते तत्र पर्यवसानं भविष्यति इति। यतोहि मया कथमुक्तं, सूत्रकारेण
अन्यत्वेन प्रतीयमानस्य अंशस्य निषेधः क्रियते एवं खलु एवं तद् अनन्यत्वम् इत्युक्तं तर्हि अन्यत्वं नास्ति इति लभ्यते तच्छब्देन कारणीभूतं ब्रह्म गृह्यते तर्हि तस्मात् अनन्यत्वं तस्मात् अनन्यत्वं तदनन्यत्वं तर्हि तस्मात् अन्यत्वेन प्रतीयमानस्य अंशस्य सूत्रकारेण निषेधः क्रियते इति भाति एवं इदानीं घटः गृह्यताम् घटस्य ब्रह्मापेक्षया अन्यत्वेन प्रतीयमानः अंशः कः नामरूपञ्च न तु सदंशः एवं तर्हि नामरूपयोर्निषेधः कृतः एवं तदेव तस्य स्वरूपं तर्हि स्वरूपेण निषेधः कृतः जातं वा जातं जीवः गृह्यतां जीवस्य अन्यत्वेन प्रतीयमानः जीवस्वरूपे कः अंशः न तु चैतन्यांशः चैतन्यांशः एवं किन्तु विशेषणांशः अन्तःकरणम् एवं तत्तु न स्वरूपं तत् स्वरूपं न तस्य निषेधः कृतः तस्मात् स्वरूपेण निषेधो नास्ति एवञ्च एकया उक्त्या जीवस्य स्वरूपेण निषेधो नास्ति घटपटादिप्रपञ्चस्य तु स्वरूपेण निषेधो वर्तते इति व्याख्यातम् इति अग्रे गच्छामः इदानीम् एवं सूत्रस्य स्वारस्यं वर्तते तदनन्यत्वम् आरम्भणशब्दादिभ्यः तस्मात् कारणात् परमार्थतः अनन्यत्वं व्यतिरेकेणाभावः कार्यस्यावगम्यते कुतः आरम्भणशब्दादिभ्यः आरम्भणशब्दस्तावत् एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञाय दृष्टान्तापेक्षायाम् उच्यते यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इति अत्रापि पश्यन्तु अनया श्रुत्यापि अत्रापि विवादो भवति अत्र मिथ्यात्वमुच्यते वा न वा इति तत् सिद्धवत्कृत्य सूत्रकारेण हेतुतया उपक्षिप्तमस्ति तस्मात् तस्याः विश्रुतेः अर्थो निरूपणीयः निरूप्यते एतदुक्तं भवति एकेन मृत्पिण्डेन परमार्थतो मृदात्मना विज्ञातेन मृत्पिण्डेन इत्यत्र पिण्डांशस्य विवक्षा नास्ति अतः परमार्थतो मृदात्मना विज्ञातेन इति योजितं मृदात्मना इत्यस्ति यतः पिण्डम् इति किमर्थं सूत्रे श्रुतौ उपात्तम् इत्युक्ते यद्यपि पिण्डत्वेन रूपेण तस्य उपादानत्वं नास्ति परन्तु यदा किञ्चित् प्रदर्शनीयं तर्हि पिण्डं वा चूर्णं वा किञ्चित् विकार एव खलु लोके प्रदर्शयितुं शक्यते केवलामृत् प्रदर्शयितुं शक्यते वा केवलामृत् प्रदर्शयितुं न शक्यते यत् प्रदर्श्यते तत् चूर्णं वा भवति पिण्डं वा भवति किमपि भवति पिण्डो वा भवति तर्हि सर्वोपि पदार्थः लोके किञ्चित् विकारभावेनैव लोके तिष्ठति इति कृत्वा प्रदर्शनाय पिण्डं स्वीकृतं तावदेव मन्तव्यम् इति कृत्वा पिण्डत्वेन रूपेण विवक्षा नास्ति अतः भाष्यकारैः मृदात्मना इति तत्र पिण्डत्वांशं परित्यज्य अर्थः वर्णितः अपि च परमार्थतो विज्ञातेन इति योजितं तत् श्रुतौ नास्ति यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् तत्र मृत्पिण्डेन विज्ञातेन सर्वं मृण्मयं विज्ञातं स्यात् अंशद्वयं योजनीयं विज्ञातेन परमार्थतः इति अंशद्वयम् एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् इत्युक्ते मृत्पिण्डेन विज्ञातेन सर्वं विज्ञातं स्यात् एकेन विज्ञातेन सर्वं विज्ञातं तत्र विज्ञातेन इति अध्याहारः कृतः तत्र किं प्रमाणम् इत्युक्ते एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञाय इत्युक्तं खलु तत्र तात्पर्यग्राहकतया इदमुच्यते एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञाय खलु उच्यते तर्हि एकविज्ञानं सर्वविज्ञानम् अंशद्वयमस्ति अतः तद् सा प्रतिज्ञा एव अत्र विज्ञातेन इत्यस्य अंशस्य अध्याहारे तात्पर्यग्राहिका एकेन मृत्पिण्डेन मृदात्मना विज्ञातेन इत्यस्ति सर्वं मृण्मयं विज्ञातं स्यात् यदा अस्माभिः किञ्चित् अध्याह्रियते अथवा लक्षणा वा स्वीक्रियते तत्र तात्पर्यग्राहकं वक्तव्यं तूष्णीम् अध्याहारः न कर्तव्यः एवमेव परमार्थतो विज्ञातेन इति च योजितं तत् कुतः परमार्थतो विज्ञातेन सर्वं मृण्मयं विज्ञातं स्यात् तत्र तस्य योजने किं प्रमाणम् इत्युक्ते तत्रापि तात्पर्यग्राहकं वक्तव्यं
मृत्तिकेत्येव सत्यम् इति श्रुतिः तात्पर्यग्राहिका। तर्हि सत्यस्य विज्ञानं परमार्थतो विज्ञानं, सत्यभूतः यः अंशः तस्यैव विज्ञानं परमार्थतो विज्ञानम् इति लोके प्रसिद्धम् इति कृत्वा मृत्तिकेत्येव सत्यम् इति श्रुतिरेव परमार्थतो विज्ञातेन इति परमार्थतः इति अंशस्य अधिकावापस्य तात्पर्यग्राहिका। तथा च एतत् तात्पर्यग्राहकद्वयबलात् भाष्यकारैः किं कृतं, परमार्थतो मृदात्मना विज्ञातेन सर्वं मृण्मयं सर्वं घटशराव उदञ्चनादिकं मृदात्मकत्वाविशेषात् विज्ञातं भवेत्। कथं विज्ञातं भवेत्? मृदात्मना विज्ञातं भवेत्, तावदेव। मृदात्मना विज्ञातं भवेत् तावदेव, न तु तद्घटत्व तच्छरावत्वादिरूपेण वा अन्ततो गत्वा घटत्वशरावत्वादिरूपेण वापि न विज्ञातं भवेत्। परमार्थतः इति किम् उक्तम् आचार्यः? परमार्थतो विज्ञानम् अत्र विवक्षितं, न तु तत्तद्रूपेण विज्ञानम् इति। परमार्थतः इत्यस्य वास्तविकस्वरूपेण विज्ञानम् इत्यर्थः वा? सत्यम्, एवमेव। किं न इत्युक्ते एकविज्ञानेन सर्वविज्ञानम् इत्यत्र यत् सर्वविज्ञानमुच्यते तत् तत्तद्रूपेण विज्ञानं न, तस्य तस्य असाधारणधर्मप्रकारकविज्ञानम् अत्र सर्वविज्ञानमिति नोच्यते, तस्य प्रत्यक्षविरुद्धत्वात्। एवं न भवति खलु। मृदिज्ञातायां मृदः ये ये विकाराः लोके सम्भाव्यन्ते ते सर्वेपि तत्तद्रूपेण विज्ञाता भवन्ति वा? तर्हि दृष्टान्तानुसारेण दाष्टान्तिकं योजनीयम्। अत एव प्रतिज्ञायाः मुख्यार्थो नाम कः? प्रतिज्ञायाः मुख्यार्थः अत्र संरक्षणीयः इति भवता उच्यते, परन्तु भवता मिथ्यात्ववादिना प्रतिज्ञायाः मुख्यार्थः संरक्षितो वा इत्युक्ते अवश्यं संरक्षितः इति वक्तव्यं। यतोहि प्रतिज्ञा कथं योजनीया? एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा श्रुतिरेव स्वयं यं दृष्टान्तं त्वेन प्रदर्शयति तदनुसारेण योजनीया। तर्हि दृष्टान्ते कथं वर्तते? यथा एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातम् इति अस्ति। तर्हि मृद्विज्ञानेन मृण्मयानां सर्वेषां विज्ञानम् इत्युक्ते इदं कीदृशमस्ति लोके? मृत्वेन विज्ञानमेव, मृण्मयत्वेन विज्ञानमेव, तदपेक्षया अन्यत् किमपि विज्ञानं लोके न भवति। घटस्य के आकारविशेषाः वर्तन्ते इति वा, अयं घटो वा शरावो वा अन्ये वा के विकाराः तत्र असाधारणधर्माः के इति न ज्ञातुं शक्यन्ते, नैव ज्ञायन्ते। तस्मात् दृष्टान्तः यथा लोके स्थितः तथैव खलु दाष्टान्तिकं योजनीयं। तस्मात् दृष्टान्तपरीक्षायां प्रथमतः किं ज्ञायते? मृदिज्ञातायां मृदः ये ये विकाराः ते सर्वेपि मृण्मया भवन्ति इति ज्ञायते, तावदेव। तत्र सर्वत्र अनुगतः यः अंशः सः पारमार्थिकः अंशः इति आपेक्षिकं पारमार्थिकत्वम् आदाय व्यवहारः। दृष्टान्ते तावदेव सर्वानुगतः अंशः तत्र सत्यम् इत्युच्यते खलु। सत्यांशः, सत्यम् इत्यस्य का परिभाषा? सत्यम् इत्यस्य का परिभाषा? गीतायां या परिभाषा स्वीकृता सा अत्र स्वीकर्तव्या। किं नासतो विद्यते भावो नाभावो विद्यते सतः। तत्र किं कथं परिभाषा कृता? यद् येन रूपेण निश्चितं तत् स्वं रूपं न व्यभिचरति तत् सत्यम् इत्युक्तं। येन रूपेण निश्चितं यत् तद् रूपं न व्यभिचरति तर्हि तत् सत्यम् इत्युक्तं किल। इयमेव सत्यत्वपरिभाषा। तर्हि मृद्रूपेण निश्चितं वस्तु घटे वा शरावे वा उदञ्चने वा अन्यत्र वा पात्रेषु मृत्वरूपं न व्यभिचरति, अन्यानि रूपाणि व्यभिचरन्ति। मृदि अविद्यमानान्यपि रूपाणि शरावादौ दृश्यन्ते। तर्हि येन रूपेण अव्यभिचरितत्वं मृदः मृत्वेन रूपेण तेन रूपेण मृदः सत्यत्वव्यवहारः अस्ति। इदं परमार्थसत्यत्वम् इति न वदामः, तथापि लोकरीत्या इदानीं दृष्टान्तः खलु वक्तव्यः। परन्तु सत्यत्वस्य या परिभाषा सा तत्र आपेक्षिकी वा योजयितुं शक्यते खलु। घटाद्यपेक्षया मृदः सत्यत्वम् इति आपेक्षिकं सत्यत्वमेव भवतु। यतः तस्मिन् घटशरावादौ व्यभिचरत्यपि सति मृद्रूपं न व्यभिचरति इति कृत्वा
तत्र मृदः सत्यत्वम् इति इयं रीतिः ज्ञातव्या तदर्थं खलु दृष्टान्तः प्रदर्श्यते तावदेव दृष्टान्ते ज्ञातव्यम् एवञ्च मृद्रूपमेव तत्र परमार्थतस्वरूपम् अव्यभिचरितत्वात् एवञ्च अनेन किं लभ्यते यद् अव्यभिचरितं स्वरूपं तदेव परमार्थस्वरूपम् इति एका व्याप्तिर्लभ्यते तेन दृष्टान्तेन एवञ्च समग्रं जगत् यदा परीक्ष्यते तदा अव्यभिचरितं स्वरूपं किमस्ति इत्युक्ते सदादिस्वरूपमेव अव्यभिचरितं वर्तते सदादिस्वरूपमेव अव्यभिचरितं वर्तते तर्हि तत् सदादिस्वरूपं कस्य स्वरूपम् इत्युक्ते ब्रह्मण एव स्वरूपं न तु अन्यस्य तस्मात् तदेव सत्यम् इति निर्णयो भवति अन्यत् सर्वं मिथ्या इति निर्णये पर्यवसानं भविष्यति इत्यवगन्तव्यम् एतदनुसारेण एकस्मिन् परमार्थतो विज्ञाते अन्यत् सर्वं विज्ञातं भवति इति लभ्यते अत्रापि एकविज्ञानेन सर्वविज्ञानम् इति यदा वदामः तत्र तृतीया अभेदार्थे अभेदतृतीया सा न तु प्रयोज्यप्रयोजकभावः विवक्षितः एकविज्ञानं सर्वविज्ञानस्य प्रयोजकम् इति अर्थो नास्ति एकविज्ञाने जाते सर्वविज्ञानं भवति इति यथाश्रुतार्थो न किन्तु एकविज्ञानमेव सर्वविज्ञानम् इति परमार्थतो विद्यमानस्य तस्य एकस्य पदार्थस्य यद्विज्ञानं तदेव अन्येषां सर्वेषामपि अपरमार्थभूतानां विज्ञानम् इत्यर्थो विवक्षितः अस्ति एतदपि कथं ज्ञायते इत्युक्ते पश्यन्तु मिथ्याभूतानां पदार्थानां सर्वेषां विज्ञानम् इदानीं मिथ्यात्वसिद्धान्ते अङ्गीकृते प्रथमतः तत्र पूर्वपक्षिणां प्रश्नः श्रोतव्यः पूर्वपक्षिणः एवं पृच्छेयुः भवन्मते ब्रह्मविज्ञानेन प्रपञ्चविज्ञानम् इत्येतत् न शक्यते यतः ब्रह्मविज्ञाने जाते प्रपञ्चो नास्ति इदमेव खलु प्रपञ्चविज्ञानं भवति न तु प्रपञ्चः सर्वोपि ज्ञायते इति प्रपञ्चस्य मिथ्यात्वज्ञानमेव भवता आसादितं स्यात् भवदीयमतानुसारेण तर्हि ब्रह्मविज्ञाने प्रपञ्चविज्ञानम् इत्यस्य कोऽर्थः प्रपञ्चस्य अविद्यमानत्वेन ज्ञानमेव प्रपञ्चविज्ञानम् इति जातं तर्हि एकविज्ञानेन सर्वविज्ञानम् इति अस्य मुख्यार्थः आगतो वा इत्युक्ते न आगतः इति भाति अतः वक्तव्यं तं प्रति एवं यः पृच्छति तं प्रति वक्तव्यं तथा न अत्र विवक्षितार्थस्तु यः निश्चीयते सः अस्माकमपि आगतः न अस्माकमेव आगतः न तु सत्यत्ववादिनां यतोहि प्रपञ्चविज्ञानम् इत्युक्ते विवक्षितांशः प्रथमतः इदं निष्कर्ष्टव्यं ब्रह्मविज्ञानेन प्रपञ्चविज्ञानम् इत्यत्र विवक्षा नास्ति ब्रह्मविज्ञानमेव प्रपञ्चस्य विज्ञानम् इति विवक्षा ब्रह्मणः एकस्य परमार्थभूतस्य विज्ञानमेव सर्वस्यापि प्रपञ्चस्य विज्ञानं प्रपञ्चस्य परमार्थतो विज्ञानम् इति प्रपञ्चस्य येन केनचित् रूपेण विज्ञानम् अत्र न विवक्षितं किन्तु परमार्थतो विज्ञानं विवक्षितं न तु तत्तद्रूपेण विज्ञानं यतः न हि इदं अत्र योगसिद्धेः प्रकरणं विभूतिपादे अत्र किञ्चित् भुवनविज्ञानम् उच्यते तत् आपेक्षिकं यद्यपि परन्तु तत्र लोकोपयोगि तत् इदञ्च अध्यात्मशास्त्रमिति कृत्वा यद्यपि योगशास्त्रम् अध्यात्मशास्त्रं भवेत् तत्र विभूतिपादस्तु अध्यात्मशास्त्रं न नाम किं भवति तत् लोकोपयोगितया विभूतिविशेषान् वर्णयति लोकव्यवहारे एव तस्य उपयोगः न तु मोक्षे प्रतिबन्ध एव विभूतेः इत्युक्तम् अत्र तु तर्हि मोक्ष उपयोगिविज्ञानं यद्यत्र उपस्थापनीयं तर्हि तदनुसारेण अर्थो वक्तव्यः खलु प्रपञ्चविज्ञानं प्रथमतः प्रष्टव्यं प्रपञ्चविज्ञानं तत्तद्रूपेण विज्ञानं कस्य अपेक्षते बुभुक्षोर्वा मुमुक्षोर्वा इत्युक्ते ये प्रपञ्चे भोगमिच्छन्ति तेषामेव तत्तद्रूपेण विज्ञानम् अपेक्षते न तु मुमुक्षोः एवञ्च प्रपञ्चे ये व्यवहाराय किं सन्नाहवन्तः वर्तन्ते तेषामेव अत्र तत्तद्रूपेण विज्ञानस्य अपेक्षा तर्हि तेषाम् अपेक्षितं विज्ञानम् अत्र यदि उपस्थापयितुमिष्टं श्रुत्या
तर्हि भवता प्रष्टव्यम् अत्र ब्रह्मविज्ञानेन सर्वविज्ञानम् इत्युक्ते तत्तद्रूपेण विज्ञानं भवति वा इति। तत्तद्रूपेण विज्ञानं न भवति, परन्तु कस्य का अपेक्षा इदानीं तत्तद्रूपेण विज्ञानस्य मुमुक्षोः? प्रपञ्चान्तर्गताः ये केचन पदार्थाः तत्तद्रूपेण केन ज्ञातव्याः? सर्वोऽपि पदार्थाः केनापि न ज्ञातव्याः। यदस्माकं भोगोपकरणं भोगाय उपयुज्यते सः पदार्थः कस्य भोगस्य कारणं कथं निर्मातव्यः इत्यादि विज्ञानं तत्तद्रूपेण विज्ञानं तस्य तस्य उपयोगाय तत्र तत्र अपेक्षते। एतत्तु लोकव्यवहारोपयोगी विज्ञानं प्रपञ्चविज्ञानं नाम। एतत्तु मुमुक्षोर्नापेक्षते। तर्हि मुमुक्षुपेक्षितं विज्ञानम् अत्र विवक्षितम् इति स्पष्टं चेत् स्पष्टमेव। यतः कथं स्पष्टं? यतः मोक्षम् उक्त्वा प्रकरणं पर्यवस्यति, तस्य तावदेव चिरं यावन्न विमोक्ष्य अथ सम्पत्स्ये इत्यादिना मोक्षरूपं परमं संसारनिवृत्तिरूपं फलम् उक्त्वा प्रकरणं पर्यवस्यति इति कृत्वा फलरूपेण तात्पर्यलिङ्गेन इदं ज्ञायते मुमुक्षोः अपेक्षितं विज्ञानमेव अत्र सर्वविज्ञानं विवक्षितम् इति ज्ञायते। एवञ्च इदानीम् एतावता विचारेण सर्वविज्ञानम् इत्यस्य विवक्षितांशः निर्णीतः। मुमुक्षुपेक्षितं सर्वविज्ञानम् इति व्याख्येयं। तद् किमपि अध्याहर्तव्यं नास्ति, सर्वविज्ञानमिति तदेव विवक्षितमिति ज्ञायते तावदेव। एवं रूपेण मुमुक्षुपेक्षितं सर्वविज्ञानम् इति यदि विवक्षा लभ्यते तर्हि तत् कीदृशम् इति अवगन्तव्यं। प्रपञ्चस्य परमार्थतो विज्ञानम् इदमेव। परमार्थतो विज्ञानम् इत्यस्य अर्थः कः इति पुनः चिन्तनीयं। कस्यचित् पदार्थस्य परमार्थतो विज्ञानम् इत्यस्य अर्थः कः इति विचार्यमाणे परमार्थरूपं परमार्थतो विज्ञानं परमार्थरूपेण विज्ञानं। परमार्थरूपं नाम किं? परमार्थरूपम् इत्यस्य परिभाषा का? अनारोपितं रूपं परमार्थरूपम् इति। परमार्थरूपेण विज्ञानमिति भाष्यकारैः कृतं खलु। परमार्थत्वम् अनारोपितं यद्रूपं तत् परमार्थरूपं। शुक्तेः शुक्तित्वविशिष्टं यद्रूपं तत् परमार्थरूपं। रजतत्वेन रूपेण यद्रूपं प्रतीयते तद् अपरमार्थरूपम् आरोपितत्वात्। इदं पदार्थः शुक्तित्वेन रूपेण परमार्थः, रजतत्वेन रूपेण न परमार्थः इति उच्यते खलु। तर्हि अनारोपितं रूपं परमार्थरूपम् इति वक्तव्यं। तर्हि प्रपञ्चस्य अनारोपितं रूपं किं? प्रतीयमानस्य शुक्तौ प्रतीयमानस्य रजतस्यापि शुक्तेः विषये मया उक्तं रजतं प्रतीयते। रजतस्य परमार्थरूपं किम् इति केनचित् पृष्टे किं वक्तव्यं? रजतत्वम् इति न, तद् आपणस्थरजतस्य परमार्थरूपं रजतत्वम्। इदं पदार्थे प्रतीयमानस्य रजतस्य परमार्थरूपं किम् इति पृष्टे किं समाधानं स्यात्? इदं पदार्थे तादात्म्येन प्रतीयमानस्य रजतस्य परमार्थरूपं किम् इति पृष्टे किं समाधानं स्यात्? अधिष्ठानमेव इति। यतः तत्र रजते ये केचन विशेषाः प्रतीयन्ते ते विशेषाः रजतेन सहैव अध्यस्ताः वर्तन्ते। तत्र ये केचन विशेषाः रजतत्वसमानाधिकरणाः प्रतीयन्ते। तत्र प्रातिभासिकमात्रवृत्ति एकं रजतत्वं प्रतीयते। अन्येपि केचन विशेषाः तत्र इदं रजतम् एतादृशमित्येवं प्रतीयते। तस्मात् तत्र ते सर्वेपि विशेषाः रजतेन सहैव तत्र रजततुल्ययोगक्षेमाः भवन्ति इति कृत्वा तेपि तादृशरूपविशिष्टं यत् रजतस्य स्वरूपं तत्सर्वं तस्य आरोपितरूपविशिष्टमेव स्वरूपम् इति कृत्वा तत् परमार्थरूपं न भवति। एवञ्च प्रतीयमानस्य रजतस्य परमार्थरूपं किम् इति पृष्टे अधिष्ठानमेव यत् स्वरूपं बाधकालेपि अवशिष्यते तदेव स्वरूपम् आरोपितस्य परमार्थरूपम् इति वक्तव्यम्। एवञ्च प्रपञ्चस्य मिथ्यात्ववादः येन वादिना स्वीकृतः तस्य दृष्ट्या किं भवति? प्रपञ्चस्य परमार्थरूपं नाम अधिष्ठानभूतं ब्रह्मैव इति सिद्ध्यति। प्रपञ्चस्य व्यवहारोपयोगिस्वरूपं नाम किं? तदन्यदेव, तद् ब्रह्म न। तत् किञ्चित् प्रपञ्चान्तर्गतनामरूपादिकम् आदाय वक्तव्यं। तत् व्यवहारोपयोगिरूपं तदत्र विवक्षितं वा? न विवक्षितं। कुतः? मोक्षोपयोगिज्ञानस्यैव प्रस्तुतत्वात् पूर्वोक्तरीत्या। एवञ्च मोक्षोपयोगिज्ञानं प्रस्तुतं चेत्
परमार्थरूपं वक्तव्यं। तच्च किं भवति अधिष्ठानभूतं ब्रह्मैव इति भवति। एवञ्च किं जातं ब्रह्मस्वरूपस्य अधिष्ठानभूतस्य ब्रह्मणः यत् स्वरूपविज्ञानं तदेव तस्य तत्र आरोपितस्य सर्वस्यापि परमार्थस्वरूपविज्ञानम् इत्यागतम्। एकस्यां रज्जौ आरोपितानां सर्पमालादीनां यत् परमार्थतो विज्ञानं तद् रज्जुस्वरूपविज्ञानमेव इति। एवञ्च रज्जुस्वरूपविज्ञानेन तत्र आरोपितानां सर्वेषां विज्ञानम् अन्यत् किञ्चित् जायते इति न विवक्षा। तत्रापि रज्जुस्वरूपस्य यत् वास्तविकस्वरूपस्य विज्ञानं तदेव तत्र आरोपितानां पदार्थानां सर्वेषां परमार्थस्य परमार्थविज्ञानम् इत्यागतं। यथा तथैव अत्रापि ब्रह्मस्वरूपविज्ञानमेव तत्र आरोपितस्य सर्वस्यापि परमार्थतो विज्ञानम् इति पर्यवस्यति। एवञ्च किं भवति एकविज्ञानेन वस्तुगत्या एकविज्ञानेन इति तस्मदीयं पदं। श्रुतौ एकविज्ञानेन सर्वविज्ञानम् इति शब्दो नास्ति। यथा सौम्य न तत्र कस्मिन् ज्ञाते सर्वमिदं ज्ञातं भवति इत्येव तत्र इत्येवं रूपेण प्रतिज्ञा। तदन्यत्र मुण्डके अत्र किं भवति उततमादेशम् अप्राक्ष्यो येन अश्रुतं श्रुतं भवति। अत्रापि येन इति तृतीया। तां तृतीयाम् आदाय येन विज्ञातेन इत्युच्यते खलु। येन विज्ञातेन अथवा येन विज्ञानेन इति सा तृतीया अत्र उच्यते। सा तृतीया अभेदतृतीया इति। एवम् उततमादेशम् अप्राक्ष्यो येन अश्रुतं श्रुतं भवति। येन ज्ञातेन तत्र योजनीयं। येन ज्ञातेन इत्युक्ते येन ज्ञानेन इति पर्यवसानं। तत्र अभेदतृतीया। तत् अधिष्ठानरूपस्य यद्विज्ञानं तदेव आरोपितस्य परमार्थतो विज्ञानम् इति। एवञ्च एवं रूपेण यदि व्याख्यानं कर्तव्यं तर्हि अवश्यं जगन्मिथ्यात्ववादः अङ्गीकर्तव्यः। कुतः इत्युक्ते यदि जगतः सत्यत्ववादः स्वीक्रियते तर्हि जगतः अधिष्ठानं ब्रह्म इति नैव सिद्ध्यति। तस्मात् जगतः घटपटादीनां पदार्थानां तत्र प्रतीयमाननामरूपाद्यात्मना एव वस्तुतः सत्यत्वम् इति स्वीक्रियते तर्हि तेषां घटपटादीनां परमार्थतो विज्ञानं नाम तत्र प्रतीयमाननामरूपादिविशिष्टरूपेण यद्विज्ञानं तदेव तत्र परमार्थतो विज्ञानं भवति। तर्हि तदेव अत्र विवक्षितमिति वक्तव्यं भवति। तर्हि प्रतिज्ञा दृष्टान्तश्च असङ्गत एव भवति। यतोहि पूर्वोक्तरीत्या मृदिज्ञातायां मृद्विकाराणां सर्वेषां नामरूपात्मना विशिष्टरूपेण विज्ञानं तु न भवत्येव। नैव भवति लोकविरुद्धं तत्। एवमेव ब्रह्मणि ज्ञातेपि प्रपञ्चस्य सत्यभूतस्य ये असाधारणधर्माः ते धर्माः ज्ञायन्ते वा? अवश्यं न ज्ञायन्ते। कस्मिन्नपि मोक्षशास्त्रे एवं नास्ति। विशिष्टाद्वैतमतं वा द्वैतमतं वा यत्किमपि भवतु कस्यापि मते ब्रह्मणि ज्ञाते प्रपञ्चः सर्वोपि तत्तद्रूपेण तस्य ये असाधारणधर्माः तादृशधर्मविशिष्टरूपेण प्रपञ्चः ज्ञायते इति केनापि न वक्तुं शक्यते। तर्हि भवता कथं योज्यते? भवता सर्वथा योजयितुं न शक्यते इयं प्रतिज्ञा। केवलं प्रपञ्चस्य ब्रह्मणश्च द्रव्यभेदो नास्ति इति ज्ञानम् अत्र विवक्षितम् इति विशिष्टाद्वैतिना वक्तव्यम्। अनेन किं प्रयोजनं? किमपि प्रयोजनं नास्ति। अनेयोर्द्रव्यभेदो नास्ति, मास्तु तावदेव, कोऽपि उपयोगो नास्ति। माध्वमतरीत्या तु अत्यन्तं विलक्षणः अर्थः अस्याः श्रुतेः। एकेन मृत्पिण्डेन सर्वं मृन्मयं विज्ञातं स्यात् इत्युक्ते मृत्तिकेत्येव सत्यम् इत्यस्य अत्यन्तं विलक्षणः अर्थः। मृत्तिका इति संस्कृतपदमेव साधुपदं, तस्य अपभ्रंशास्तु संस्कृताः न भवन्ति इति तत्र अर्थः। मृत्तिका इति मृत्तिकेत्येव सत्यम् इत्युक्ते मृत्तिका इति संस्कृतपदं वर्तते खलु, सा तत्पदमेव साधुपदं व्याकरणसंस्कृतत्वात्। अन्येषां पदानां साधुत्वं नास्ति इति यथा इति एवं दृष्टान्तः योजितः। तर्हि साधुपदे ज्ञाते अन्यत् सर्वं तस्य अपभ्रंशादिकं नैव ज्ञातव्यमस्ति। साधुपदे नैव व्यवहारसम्भवे इत्यादि किमपि योजितं तत् इदानीं नैव विचारणीयमेव अस्ति।
एवञ्च एकविज्ञानेन सर्वविज्ञानम् इत्युक्ते एकविज्ञानात्मकं सर्वविज्ञानम् इति केन उपपादयितुं सम्यक् उपपादयितुं शक्यते इति चेत् जगतः अपरमार्थत्वं ये वदन्ति तर्हि तेषां ब्रह्मण्यध्यस्तत्वं स्वीक्रियते तर्हि ब्रह्मैव तस्य परमार्थं स्वरूपमिति परमार्थतो विज्ञानं नाम अधिष्ठानस्यैव विज्ञानम् आरोपितस्य परमार्थतो विज्ञानम् इति लोके प्रसिद्धत्वात् लोकप्रसिद्धरीत्या एव अत्र प्रतिज्ञार्थः सम्यक् अस्माभिः निरूपयितुं शक्यते यदि जगतः सत्यत्वं स्वीक्रियेत तर्हि एवं न निरूपयितुं शक्यते यतः अधिष्ठान आरोप्यभावस्य अस्वीकारात् यदि प्रपञ्चोऽपि सत्यः तर्हि ब्रह्म अधिष्ठानम् इति तु न भवति तर्हि सर्वविज्ञानम् इत्यस्य अस्माभिरुक्तः अर्थः आनेतुमेव न शक्यते किन्तु सर्वेषां तत्तद्रूपेण विज्ञानमित्येव स्यात् तच्च लोकविरुद्धं भवति इत्येवं रीत्या तैः इयं प्रतिज्ञा उपपादयितुं न शक्यते इत्येवं वाक्यार्थः वक्तव्यः अत्र अद्य पङ्क्तिस्तु न पठिता अग्रे भवतु परन्तु अयं विषयस्तु अत्र निरूपणीयः इति कृत्वा मया उक्तं यतः पूर्वमपि प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोतात् इत्युक्तं प्रतिज्ञायाः दृष्टान्तस्य च अन्यत्रापि उपयोगः क्रियते अग्रेपि आकाशस्य उत्पत्तिं यत्र श्रावयति तत्र वियदधिकरणम् इति अग्रे अस्ति तत्र प्रतिज्ञायाः अस्याः प्रतिज्ञायाः उपयोगः क्रियते एवं बहुत्र क्रियते प्रतिज्ञा अहानिरव्यतिरेकात् शब्देभ्यः इत्येवं वेदधिकरणे सूत्रं वर्तते एतदुक्तं भवति इदानीं पठामि किञ्चित् भाष्यम् एतदुक्तं भवति एकेन मृत्पिण्डेन परमार्थतो मृदात्मना विज्ञातेन सर्वं मृन्मयं घटशरावोजन् उदञ्चनादिकं मृदात्मकत्वाविशेषात् विज्ञातं भवेत् पश्यन्तु मृदात्मकत्वाविशेषात् तत्र तावन्मात्रेण मृदात्मकत्वाविशेषात् यदा मृन्मयत्वेन विज्ञातं भवेत् तत् केन रूपेण विज्ञानम् अत्र विवक्षितम् इत्यपि श्रुतौ स्पष्टं मृन्मयं विज्ञातं स्यात् एवं खलु एकेन मृत्पिण्डेन सर्वमिदं मृन्मयं विज्ञातं नाम मृन्मयत्वेन प्रकारेण विज्ञातं स्यात् तावदेव तच्च मृद्रूपम् इदानीं सत्यम् इत्यपि यतोहि सर्व अव्यभिचरितत्वात् सः न्यायः अत्र अस्माकं दाष्टान्तिके अपेक्षते यद् अव्यभिचरितं स्वरूपं तदेव सत्यम् इति यतः वाचारम्भणं विकारो नामधेयं वाचैव केवलम् अस्ति इत्यारभ्यते विकारः घटः शरावः उदञ्चनं चेति न तु वस्तुवृत्तेन विकारो नाम कश्चिदस्ति नामधेयमात्रं ह्येतदमृतं मृत्तिकेत्येव सत्यम् इति श्रुत्यर्थः रामानुजादिरीत्या अत्र वाचारम्भणमित्यस्य अन्यथा अर्थः कृतः वाचा इत्यस्य तृतीया वर्तते तत्र चतुर्थ्यर्थः स्वीक्रियते एका लक्षणा अनन्तरं वाचा इत्यस्य वाग्व्यवहाराय इत्यर्थः स्वीक्रियते वाग्व्यवहाराय आरभ्यते इति वाग्व्यवहाराय जन्यते घटादिकं किमर्थं जायते इत्युक्ते वाग्व्यवहारस्य कृते तदपेक्षते अन्यथा न भवति वाग्व्यवहारः अन्येपि व्यवहाराः सर्वेषां व्यवहाराणाम् उपलक्षणम् एवं स्वीकृतं स च अर्थः युक्तो वा इत्युक्ते न युक्तः यतोहि प्रथमतः लक्षणादिदोषो वर्तते अनन्तरं मृत्तिकेत्येव सत्यम् इत्यनेन एकवाक्यतां सम्यक् न भवति वाचारम्भणं विकारो नामधेयम् अत्र वाक्यशैलीं पश्यन्तु वाचारम्भणं केवलं वाचारम्भणम् इत्युक्ते केवलम् इति लभ्यते खलु केवलम् इति कस्मात् लब्धं वाचारम्भणं विकारो नामधेयं केवलम् इति भाष्यकारैः उच्यते शब्दः केवलम् इति शब्दस्तु श्रुतौ नास्ति तर्हि कथं लब्धम् इति चेत् नामधेयम् इति शब्दः लब्धं नामधेयम् इति शब्दस्य केवलम् इत्यर्थो वा इति चेत् तात्पर्यार्थः नामधेयमात्रम् इति शब्दमात्रम् अर्थो नास्ति इत्युच्यते एवं मिथ्यात्वमर्थः तदेव मिथ्यात्वमर्थः तदपि कथं लभ्यते इत्युक्ते तात्पर्यगत्या लभ्यते यजन्ते यं दम्भेनाविधिपूर्वकं गीतायामस्ति किल नामयज्ञैस्ते दम्भेनाविधिपूर्वकम् इत्यस्ति
ये दम्भेन अविधिपूर्वकं यजन्ते ते नामयज्ञैः यजन्ते। अस्य अर्थः कः? यज्ञाभासः सः न तु वास्तविको यज्ञः इति। अविधिपूर्वकं यजन्ते तर्हि मिथ्याभूतो यज्ञः सः, न तु वास्तविको यज्ञः। तत्र नामशब्दः प्रयुक्तः। नाममात्रं ह्येतत् इत्युक्ते अर्थो नास्ति। तस्मिन् अर्थे अत्र नामधेयम् इति पदं वर्तते। नामधेयपदस्यापि स एव अर्थो ग्राह्यः इत्यत्र किं प्रमाणं? मृत्तिकेत्येव सत्यम् इति शब्दः। सत्यं मृत्तिकेत्येव सत्यं, कारणमेव सत्यं, कारणस्य प्रतिनिधिः सः मृत्तिका इति। मृत्तिका इत्यत्र तात्पर्यं नास्ति, कारणं सत्यम् इत्यर्थः। तत् कथं ज्ञायते? मृत्तिकेत्येव इति शब्देन ज्ञायते। अन्यथा मृत्तिका सत्यम् इति पर्याप्तमासीत्। अत्र प्रतिपदं तात्पर्यं वर्तते। अत्र श्रुतौ मृत्तिकेत्येव, मृत्तिकायाः सत्यत्वं कथयितुम् अत्र श्रुतिः न प्रवर्तते। यदि मृत्तिकायाः सत्यत्वं वक्तुम् आगता स्यात् तर्हि मृत्तिका सत्यमिति वक्तव्यमासीत्। मृत्तिका इत्येव इत्युक्ते सा रीतिः सर्वत्र अवगन्तव्या इति। घटापेक्षया मृत्तिका सत्या इति यथा लभ्यते। एवं प्रकारवचनः तदेव मृत्तिका इति यथा इयं रीति, यथा इयम् एवम् उच्यते तथा इति शब्दः तत्र सार्थको वर्तते। एवम् अनुगतत्वात् अव्यभिचरितत्वात् घटापेक्षया मृत्तिका सत्या इति यथा व्यवहर्तुं शक्यते, तत्र सर्वाव्यभिचारी यत् परमकारणं तत् सत्यम् इति वक्तव्यं भवति। इत्येवं रीतिसूचनाय इति शब्दः मृत्तिकेत्येव, तत्रापि सत्यम् इति शब्दप्रयोगः। मृत्तिकेत्येव सत्यम् इति एव शब्दोऽपि वर्तते। तर्हि किं भवति? मृत्तिकाशब्दस्तु कारणस्य प्रतिनिधिः इति उक्तं। तर्हि कारणमित्येव सत्यं, कारणमेव सत्यम् इति आयाति। पुनः इत्येव इति नापेक्षते। मृत्तिकेत्येव इत्यनेन कारणमेव इत्यर्थो लब्धः। मृत्तिकेत्येव इत्यनेन कारणमेव इत्यर्थो लब्धः। तर्हि कारणमेव सत्यम् इत्युक्ते अन्यस्य सत्यत्वं परिसङ्ख्यायते इति ज्ञायते। कार्यमात्रस्य सत्यत्वं परिसङ्ख्यायते। सत्यत्वं नाम किं? परमार्थत्वम्। अत्र रामानुजैः किं कृतं? सत्यम् इत्यस्य अन्यत् किमपि प्रामाणिकम् इति वा किमपि अर्थः स्वीकृतः, अन्यः अर्थः आनीतः। एवञ्च क्लेशो वर्तते मिथ्यात्ववादस्य अनङ्गीकारे अस्याः श्रुतेः व्याख्याने स्वारस्यं न लभ्यते। अस्माकं तु पश्यन्तु, कारणमेव सत्यम् इत्युक्तं, तर्हि कार्यम् अनृतम् इति तत्रैव लब्धम्। अत एव कार्यम् अनृतम् इति यदा सूचनं लब्धं तर्हि नामधेयपदम् अनुकूलं जातं। नामधेयपदस्य नाममात्रम् इत्यर्थे व्याख्यानसम्भवात्। अत एव वाचारम्भणमिति शब्दोऽपि अनुकूलो जातः। केवलं वाचैव आरभ्यते, केवलं नामधेयमात्रं वाङ्मात्रमेव अस्ति, अर्थो नास्ति। अर्थो नास्ति इति यदा निषेधः क्रियते, अर्थः प्रत्यक्षदृश्यः अर्थः अस्ति किल इत्युक्ते सत्यं परमार्थतो नास्ति, व्यावहारिकसत्यमात्रं तत् इति अस्माभिः स्वयमेव योजनीयम्। श्रुतिस्तु साक्षात् निषेधमेव करोति, अर्थो नास्ति शब्दमात्रम् इत्युच्यते। अर्थो नास्ति वा? तर्हि प्रत्यक्षस्य कः विषयः इति पश्चात् चिन्तायां प्रत्यक्षस्य केनचित् विषयेण भवितव्यम् इति अन्यथानुपपत्या श्रुतिविरोधं विना प्रत्यक्षयोग्यः कश्चित् अर्थः कल्प्यते, स च कल्प्यमानः व्यावहारिको भवति, न तु पारमार्थिकः। इत्येवं सत्तात्रैविध्यादि प्रक्रिया शास्त्रचिन्तकैः आनेतव्या। श्रुतिस्तु कथं ब्रूयात्? नास्ति इत्येव ब्रूयात्, नेह नानास्ति इत्येव। तद्वदेव प्रपञ्चः नाममात्रं, कोऽपि अर्थो नास्ति इति यदा श्रुतिर्वदति प्रत्यक्षविरोधश्च परिहर्तव्यः। तर्हि किं कर्तव्यं? परमार्थतः कोऽपि पदार्थो नास्ति, पारमार्थिकपदार्थो नास्ति नाम्नः। घटपटादिपदस्य अर्थत्वेन कल्पयितुं शक्यः पारमार्थिकपदार्थो नास्ति इति श्रुतेर्विवक्षा। इत्येवं मिथ्यात्ववादिनां योजनप्रकारः ज्ञातव्यः। वाचैव केवलम् अस्ति इत्यारभ्यते विकारः घटः शरावः उदञ्चनं च इति, न तु वस्तुवृत्तेन विकारो नाम कश्चिदस्ति। वस्तुवृत्तेन इत्युक्ते परमार्थतः इत्यर्थः। वस्तुवृत्तम् इति शब्दस्य परमार्थः इति पर्यायपदम्। विकारो नाम कश्चिदस्ति, नामधेयमात्रं ह्येतत् अनृतं, मृत्तिकेत्येव सत्यम् इति।
एष ब्रह्मणो दृष्टान्तः अम्नातः तत्र श्रुतात् वाचारम्भणशब्दात् दार्ष्टान्तिकेऽपि ब्रह्मव्यतिरेकेण कार्यजातस्य अभाव इति गम्यते। पुनश्च तेजोबन्नानां ब्रह्मकार्यतामुक्त्वा पश्यन्तु इयं रीतिः अग्रेपि छान्दोग्ये अनुवर्त्यमाना दृश्यते। तेजोबन्नानां ब्रह्मकार्यतामुक्त्वा तेजोबन्नानां त्रयाणां तेजः आपः अन्नं पृथिवी एवञ्च तेजोबन्नानां ब्रह्मकार्यतामुक्त्वा कार्याणां तेजोबन्नव्यतिरेकेण अभावं ब्रवीति। तत्रापि कारणव्यतिरेकेण कार्यस्य अभावं ब्रवीति। अपागादग्नेरग्नित्वं वाचारम्भणं विकारो नामधेयं त्रीणि रूपाणि इत्येव सत्यम् इत्यादिना। एतत्तु तत्रैव पठितं, पुनः व्याख्यानं नापेक्षिते। आरम्भणशब्दादिभ्यः इति आदिशब्दात् ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि इदं सर्वं यदयमात्मा ब्रह्मैवेदं सर्वं आत्मैवेदं सर्वं नेहनानास्ति किञ्चन इत्येवमाद्यपि आत्मैकत्वप्रतिपादनपरं वचनजातम् उदाहर्तव्यम्। एवञ्च अत्र सर्वत्रापि आत्मैकत्वं केनाभिप्रायेण उच्यते इति चेत् प्रपञ्चमिथ्यात्वाभिप्रायेण उच्यते। ऐतदात्म्यमिदम् इदं सर्वम् एतदात्मकम् इदं सर्वं यदयम् आत्मा ब्रह्मैव इदं सर्वम्। अत्र तादात्म्यम् उच्यमानं कीदृशं तादात्म्यम्? आरोपिततादात्म्यं, न तु वास्तविकतादात्म्यम् इति निर्णयो भविष्यति। कुतः? प्रपञ्चमिथ्यात्वादेव। प्रपञ्चो यदि सत्यः स्यात् तर्हि सत्येन प्रपञ्चेन सह कथं तादात्म्यम् अत्यन्तविलक्षणत्वम् इदानीं बाधकं भवति। अत्यन्तविलक्षणेन सत्येन प्रपञ्चेन सह कथं तादात्म्यम् इति प्रश्नस्तु तिष्ठत्येव। तस्यापि परिहारः, वास्तविकपरिहारो वक्तव्यश्चेत् मिथ्यात्वाद एव स्वीकर्तव्यः इति। कथञ्चित् पूर्वपक्षिणाम् उपरि तर्केण जयमात्रं पर्याप्तं चेत् पूर्वोक्तरीत्या यत्किञ्चित् वक्तुं शक्यते, भवतु तादात्म्यम् इत्येव। तत् जल्पकथायां युज्यते, वादकथायां तु तथा न। केवलं पूर्वपक्षिणां पराजयकरणं, मुखपिधानमात्रं न अस्माकं पर्याप्तम् इति कृत्वा मिथ्यात्ववादमादायैव वस्तुतः समाधानं वक्तव्यम् इति अत्र उपदिश्यते। नेहनानास्ति किञ्चन इत्येवमाद्यपि आत्मैकत्वप्रतिपादन परं वचनजातम् उदाहर्तव्यं। न च अन्यथा एकविज्ञानेन सर्वविज्ञानं सम्पद्यते। न च अन्यथा, एवं यदि मिथ्यात्ववादो न स्वीक्रियते तर्हि एकविज्ञानेन सर्वविज्ञानम् इत्येतत् नैव सम्पद्यते। तत् मया एतावत्पर्यन्तं विस्तरेण तदेव व्याख्यातं, कुतो न सम्पद्यते इति। तस्मात् यथा घटकरकाद्य आकाशानां महाकाशादनन्यत्वं, यथा च मृगतृष्णिकोदकादीनाम् ऊषरादिभ्यः अनन्यत्वं दृष्टनष्टस्वरूपत्वात् स्वरूपेण अनुपाख्यत्वात् एवम् अस्य भोग्यभोक्त्रादिप्रपञ्चजातस्य ब्रह्मव्यतिरेकेण अभावः इति द्रष्टव्यम् इति। घटकरकाद्याकाशानां महाकाशादनन्यत्वं मिथ्यात्वे दृष्टान्तः। घटाकाशः, करकाकाशः एतत् सर्वं मिथ्या, महाकाशः सत्यः। मृगतृष्णिकोदकादीनाम् ऊषरादिभ्यः अनन्यत्वं कुतः? दृष्टनष्टस्वरूपत्वात्। यत्र दृष्टं तत्रैव नष्टं। प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वमिति। यत्र प्रतिपन्नं तत्रैव पश्चात् न प्रतीयते। अत्रापि यस्यां मृति घटदशायां घटस्य आकारविशेषप्रतिपन्नः, तस्यामेव मृति शरावदशायां ते आकारविशेषः न प्रतिपद्यन्ते इति कृत्वा नामरूपादिविशिष्टरूपेण तेषां मिथ्यात्वम् इति तत्रैव दृष्टान्तीक्रियते इति अनुपाख्यत्वात्। एवम् अस्य भोग्यभोक्त्रादिप्रपञ्चजातस्य ब्रह्मव्यतिरेकेण अभावः इति द्रष्टव्यं, मिथ्यात्वमेव इति पूर्वोक्तरीत्या। अनुपाख्यत्वात् इत्युक्ते असत्वात् इत्यर्थः। असत्वात् इत्येव वाच्यार्थः। तद् मिथ्यात्वाभिप्रायेण सः शब्दः उक्तः तावदेव। न उपाख्यत्वं नाम अस्ति इति प्रतीतिविषयत्वम् इति व्याख्यानम्। उपाख्या नाम वाचकशब्दः। आख्या इति उच्यते खलु। आख्या इत्युक्ते वाचकशब्दः।
उपाख्या इत्युक्तेपि स एव अर्थः। उपाख्यत्वं नाम शब्दप्रतिपाद्यत्वम् इति अन्ततो गत्वा उपाख्यशब्दस्य अर्थः लभ्यते। उपाख्यत्वं शब्दप्रतिपाद्यत्वं तत्र दृष्टनष्टस्वरूपत्वात् स्वरूपेण अनुपाख्यत्वात् इत्युच्यते किल। यदा दृश्यते तदानीं घटः शरावः इत्यादि शब्देन व्यवह्रियते, यदा तत्रैव न दृश्यते तर्हि न व्यवह्रियते। अस्ति इत्युच्यते, अनन्तरं नास्ति इत्युच्यते। यत्र अस्ति इत्युक्तं तत्रैव नास्ति इत्युक्तं। मृगतृष्णिका उदकादीनां विषये मृगतृष्णिका अस्ति इति दूरतः भ्रमदशायाम् अस्ति इत्युक्तं। समीपं गत्वा यदा दृश्यते तदा तदेव नास्ति इत्युच्यते। स्वरूपेणैव या मृगतृष्णिका यत्र दृष्टा तत्रैव तदेव नास्ति इत्युच्यते। अस्ति इति वक्तुं न शक्यते इति स्थितिः। यदा बाधितं तदानीम् अस्ति इत्याकारकप्रतीतिविषयत्वं तत्र न भवति किल। इदमेव अनुपाख्यत्वम् इत्यनेन विवक्षितं। स्वरूपेण अनुपाख्यत्वात् उपाख्यातुम् अशक्यत्वात् बाधदशायाम्। एवञ्च बाधितत्वात् इति तात्पर्यं तावदेव, स्वरूपेण बाध्यमानत्वात् इति। अत्र अन्यः कश्चन प्रश्नः, तम् उक्त्वा अहम् अद्य समापयामि। केचन पृच्छन्ति, अस्मिन् प्रकरणे यदि श्रुतिः मिथ्यात्वं व्युत्पादयितुम् इच्छति तर्हि मृद्घटदृष्टान्तः श्रुत्या न देयः आसीत्, किन्तु शुक्तिरूप्यदृष्टान्तो वा मृगतृष्णिकोदकादिदृष्टान्तो वा तादृशं किञ्चित् दातव्यं। भाष्यकारस्तु स्वयं योजयति मृगतृष्णोदकादीनामिति। श्रुतौ तथा नास्ति। श्रुतौ तु मृद्घटदृष्टान्तो वर्तते। मृद्घटदृष्टान्ते तु घटस्य मिथ्यात्वं लोके न प्रसिद्धं, मृत्परिणामः घटः इत्येव प्रसिद्धमस्ति। तर्हि मृत्परिणामभूतस्य घटस्य मिथ्यात्वमिति लोके प्रसिद्धिर्नास्ति। एवञ्च मिथ्यात्वं व्युत्पादयितु कामेन यदि कश्चित् दृष्टान्तो दीयते तर्हि शुक्तिरूप्यदृष्टान्तो वा रज्जुसर्पदृष्टान्तो वा दीयते शास्त्रग्रन्थेषु। तद्वदेव श्रुत्या अपि तादृश एव खलु दृष्टान्तः देयः आसीत्। किमर्थं मृद्घटदृष्टान्तः दत्तः इति। श्रुत्या च न दत्तः, अनेन अत्र मिथ्यात्ववाद एव न विवक्षितः इति आयाति इति चेत् तथा न। श्रुत्या किमर्थं मृद्घटदृष्टान्तः इत्युक्ते अत्र कार्यकारणभावेन इदं प्रकरणं प्रवर्तमानमस्ति। कारणं सत्यं कार्यं मिथ्या इति रीत्या अत्र मिथ्यात्वव्युत्पादनप्रक्रिया वर्तते। छान्दोग्ये 6ष्ठाध्याये जगतो मिथ्यात्वव्युत्पादनप्रक्रिया कथमस्ति। कार्यं कार्यकारणभावम् उक्त्वा कार्यकारणभावक्रमेण परमकारणं केवलं सत्यम्, अन्यत् सर्वं कार्यं मिथ्या इति वक्तव्यं। तर्हि कार्यकारणभावस्तु यत्र लोके प्रसिद्धः तादृशमेव स्थलम् उदाहर्तव्यं। शुक्तिरूप्ययोस्तु कार्यकारणभावः प्रसिद्धो वा, यथा मृद्घटयोः प्रसिद्धः। पश्यन्तु, एतत् प्रष्टुं सुलभमिति भाति, परन्तु तथा निरूपणं सुलभं न। यथा एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् इतिवत् एकया रज्ज्वा रज्जुकार्यं सर्वं विज्ञातं स्यात् इति उच्यते चेत् रज्जुकार्यं नाम किं? सर्पमालादिकं रज्जुकार्यमिति लोके प्रतीतिरस्ति वा? रज्जौ यदध्यस्तं सर्पमालादिकं, सर्पो वा माला वा जलरेखा वा यत्किञ्चित् रज्जौ अध्यस्यमानं तत्सर्वं रज्जुकार्यम् इति लोके व्यवहारः अस्ति वा? नास्ति वा? तद् शास्त्रप्रक्रियानुसारेण आनीयते। लोके स्वारसिकः अयम् अत्र कार्यकारणभावस्थलत्वेन प्रतीयमानः दृष्टान्तः एव नास्ति। एवञ्च कार्यकारणभावस्थलं भवेत्, मिथ्यात्वं च वक्तुं योग्यं भवेत्, तादृशमेव स्थलम् आनेतव्यम् इति कृत्वा मृद्घटदृष्टान्तः आनीयते। नो चेत् अन्यथा एव अस्माभिः गृह्येत। यथा एकया रज्ज्वा रज्जुकार्यं सर्वं विज्ञातं स्यात् इत्युक्ते रज्जुकार्यं रज्जोः रूपरसादिकमित्येव स्यात्, रूपगन्धादिकमित्येव स्यात्, अन्यत् किमपि गृहीतं स्यात्। तदा एवञ्च अपेक्षितार्थस्तु न लभ्येत। तस्मात् मृद्घटदृष्टान्तमेव श्रुतिः प्रदर्शयति। अस्तु, मृद्घटदृष्टान्ते प्रदर्श्यमाने मिथ्यात्वं कथं लभ्यते? तत्र तु परिणामः खलु वर्तते इति। मृदः विवर्तो नास्ति घटः इति। कथं तर्हि घटस्य मिथ्यात्वं यथा इति लोके प्रसिद्धिरेव नास्ति किल इत्युक्ते तथा न। अत्रापि
तत्र विवर्तो वा परिणामो वा इति इदानीम् अपेक्षा नास्ति, परिणामः एव भवतु, तथापि यादृशं मिथ्यात्वम् इह निरूपयितुम् इष्टं तादृशं तत्रापि आपेक्षितं निरूपयितुं शक्यते। तत् कथमिति मया पूर्वमेव निरूपितम्। अव्यभिचरितस्यैव सत्यत्वं, व्यभिचरितं मिथ्या इति खलु विवक्षा वर्तते। गीताभाष्योक्तरीत्या येन रूपेण न व्यभिचरति तत् सत्यम् इति विवक्षा वर्तते। तर्हि मृदात्मनां न व्यभिचरति, तस्मात् मृदेव सत्यं, सत्या, घटशरावादयस्तु मिथ्या, मिथ्याभूताः व्यभिचरितत्वात् इति। एवञ्च अव्यभिचरितत्वरूपं सत्यत्वम् अत्र विवक्षितं। तथा च अन्ततो गत्वा अव्यभिचरितपदार्थः कः, मृत्तिका न, किन्तु परमार्थसत्यं परमकारणं ब्रह्मैव इति ब्रह्मणः परमकारणत्वे निर्णीयमाने, श्रुत्या पूर्वोक्तरीत्या उच्यमाने विलक्षणादीनां दोषाणां च पूर्वमेव तत्र कार्यकारणभावनिरूपणे बाधकत्वं नास्ति इति चेदा स्थापितं, तर्हि किं भवति? ब्रह्मैव जगत्कारणमिति निर्णीयते, तस्यैव परमकारणस्य सत्यत्वमिति भविष्यति, तस्य सर्वस्यापि अन्यस्य ततोऽन्यस्य सर्वस्यापि मिथ्यात्वम् इति च परिवस्यति। एवञ्च अव्यभिचरितं सत्यं व्यभिचरितं मिथ्या इत्येवं रूपेण मिथ्यात्वव्युत्पादनम् अत्र विवक्षितं। तथा सति मृद्घटदृष्टान्तोपि सम्यगेव योजयितुं शक्यते इति मन्यते श्रुतिः। अतः मृद्घटदृष्टान्तमादाय अत्र मिथ्यात्वव्युत्पादनं कृतम् इति। तत्र व्युत्पादनं यदा क्रियते, व्युत्पादनं यत् दृष्टान्तत्तु न्यायं प्रदर्शयति, न्यायः यदा आनीयते तर्हि तेन न्यायेन ब्रह्मण एव सत्यत्वम् इति सिद्ध्यति। तस्यापि यदा कार्यकारण भावम् उक्त्वा यदा सत्यत्वम् उच्यते तर्हि कारणत्वेन रूपेण सत्यत्वं भवति वा अथवा केवलरूपेण सत्यत्वं भवति वा इति पुनः शङ्का भवति। तदानीं वक्तव्यं केवलरूपेणैव सत्यत्वं न तु कारणत्वेन रूपेण। तत् कथं ज्ञायते? यदा कार्यं मिथ्या कारणं सत्यम् इति उच्यते तर्हि कारणत्वेन रूपेण सत्यम् इति किल आयाति, न तु केवलरूपेण सत्यम् इति शङ्का स्यात्। तदा किं वक्तव्यं? केवलरूपेण सत्यमित्येव भविष्यति, न तु कारणत्वेन रूपेण इति। यतः कार्यस्य सर्वस्य मिथ्यात्वम् उक्त्वा कारणस्य सत्यत्वं वदति श्रुतिः। कार्यस्य सर्वस्य मिथ्यात्वे यत्किञ्चिदपि कार्यं सत्यं नावशिष्यते, सर्वं कार्यं मिथ्या इति यदा आगतं तर्हि कार्यमात्रस्य मिथ्यात्वे कार्यं यदि मिथ्याभूतकार्यनिरूपिता या कारणता सापि मिथ्या भवति। कारणं मिथ्या इति न भवति, परन्तु कारणता मिथ्या इति भवति। एवञ्च कार्यमात्रस्य मिथ्यात्वे मिथ्याभूतकार्यनिरूपिता या कारणता, कारणतायाः अवश्यं मिथ्यात्वं वक्तव्यम् इति कृत्वा ब्रह्मनिष्ठा या कारणतायाः मिथ्यात्वे आगते कारणत्व अविशिष्टं यत् स्वरूपं पर्यवस्यति तन्मात्रं सत्यमित्यायाति, न तु कारणतापि सत्यमिति। एवञ्च कारणतायाः असत्यत्वादेव कारणत्वविशिष्टरूपेण ब्रह्मणः सत्यत्वं नास्ति इति लभ्यते। कारणत्वविशिष्टरूपेण ब्रह्मणः सत्यत्वं कदा वक्तव्यं? यदि कारणत्वस्यापि सत्यत्वं तदा एव वक्तव्यं, तच्च नास्ति इति कृत्वा अन्ततो गत्वा कारणमात्रस्य कारणत्वविशिष्टरूपस्य न, केवलं कारणमात्रस्य धर्मिमात्रस्य सत्यत्वम् इति छान्दोग्ये 6ष्ठाध्याये तत्त्वमसि प्रकरणे सम्यक् अनेन प्रतिज्ञादृष्टान्तादिक्रमेण व्यवस्थापितं भवति इति द्रष्टव्यं। ब्रह्मव्यतिरेकेण अभावः इति द्रष्टव्यम्। इत्येतत् सर्वं स्वीकृत्य सूत्रकारेण आरम्भणशब्दादिभ्यः इति मिथ्यात्व व्युत्पादनाय श्रुतिसन्दर्भ एव प्रदर्शितः इति। अस्तु। ओम